Don't forget to like, comment, share, and subscribe. Like this video to show your support. Leave a comment below. We'd love to hear your thoughts or questions. Share this video with friends who might enjoy it. And don't forget to subscribe and turn on notifications so you never miss an update. Your support means everything to us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। गृहमन्त्रालयस्य उच्चाधिकारप्राप्तसमितेः लद्दाखस्य नेतॄणां च मध्ये विविधप्रकरणेषु नवदिल्ल्याम् औपचारिकः संवादः अभवत्। संवादे लेह एपेक्स बॉडी अथ कारगिल डेमोक्रेटिक अलायंस इत्येतयोः सदस्याः उपस्थिताः आसन्। भारतेन जगतः सम्पूर्णवनक्षेत्रे नवमस्थानं प्राप्य वैश्विकपर्यावरणसंरक्षणे महत्त्वपूर्णोपलब्धिः अधिगता। वार्षिकवनक्षेत्रवृद्धौ भारतस्य तृतीयं स्थानं यथावत् वर्तते। देशस्य नवीकरणीयोर्जाक्षमतायां विगतेषु 11 वर्षेषु उल्लेखनीया वृद्धिः जाता। अपि च ऋतुविज्ञानविभागेन अद्य तमिलनाडु, पुदुचेरी, उत्तरान्ध्रप्रदेशेषु वृष्टेः अनुमानं प्रकटितम्। अथ वार्ताः विस्तरेण। गृहमन्त्रालयस्य उच्चाधिकारप्राप्तसमितेः लद्दाखस्य नेतॄणां च मध्ये विविधप्रकरणेषु अद्य नवदिल्ल्यां वार्ता अभवत्। विगते मासे केन्द्रशासितप्रदेशे दुरापादितायाः हिंसायाः अनन्तरं प्रमुखविषयेषु अयं प्रथमः औपचारिकः संवादः वर्तते। उच्चाधिकारप्राप्तसमितेः माध्यमेन लेह एपेक्स बॉडी अथ कारगिल डेमोक्रेटिक अलायंस इत्येतयोः मध्ये वार्ता जाता। उपवेशनस्य अनन्तरं कारगिल डेमोक्रेटिक अलायंस इत्यस्य नेता सज्जाद हुसैन कारगिलः अवोचत् यत् अस्माकम् अध्यर्थना लद्दाखाय पूर्णराज्यस्तरप्रदानम् एव वर्तते। असौ अवदत् यत् एकस्मिन् द्वयोः च उपवेशनयोः माध्यमेन एतत् न सम्भवति। भारतेन जगतः सम्पूर्णवनक्षेत्रे नवमं स्थानं प्राप्य वैश्विकपर्यावरणसंरक्षणे महत्त्वपूर्णोपलब्धिः अधिगता। इण्डोनेशियायाः बालीनगरे खाद्यकृषिसङ्घटनेन प्रख्यापिते ऐषमो वैश्विकवनसंसाधन आकलनविवरणं प्रदत्तम्। पर्यावरणमन्त्री भूपेन्द्र यादवः अवोचत् यत् 10मस्थानात् नवमस्थानप्राप्तिः बृहदुपलब्धिः वर्तते। इयं प्रगतिः वनसंरक्षण वन्यजीव सामुदायिकप्रयासैः पर्यावरणसंरक्षणस्य दिशि सर्वकारस्य नीतीनां कार्यक्रमाणां च साफल्यं द्योतयति। श्री यादवेन उक्तं यत् वार्षिकवनक्षेत्रवृद्धौ विश्वे भारतस्य तृतीयं स्थानं यथावत् एव वर्तते। तेनोक्तं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः पदक्षेपेन एक पेड़ मां के नाम इत्यनेन सम्पूर्णदेशाय वृक्षारोपणस्य प्रेरणा प्रदत्ता। देशस्य नवीकरणीयोर्जाक्षमतायाम् उल्लेखनीया वृद्धिः सञ्जाता। इयं वृद्धिः 14-2000तमवर्षस्य तुलनायां 5 गुणाधिका वर्तते। जलविद्युत् प्रतिष्ठानैः उत्पादिता विद्युत् अतः पृथक् अस्ति। नूतन नवीकरणीयोर्जा मन्त्रालयेन उक्तं यत् प्रशासनेन 30-2000तमवर्षं यावत् 500 गीगावाट् इति परिमितं जैवाश्मोर्जायाः महत्वाकांक्षी लक्ष्यं निर्धारितम्। मन्त्रालयेन उक्तं यत् भारतस्य नवीकरणीयोर्जा वृद्धिः गतिः जगति सर्वाधिका वर्तते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य केरलस्य सबरीमला मन्दिरे पूजार्चनां कृतवती। केरलस्य 4 दिवसीय यात्रावधौ राष्ट्रपतिः तिरुवनन्तपुरमतः पत्थनमतिट्टा गतवती। सा राजमार्गेण पर्वतीयमन्दिरे आधारस्थलं पम्पां प्रति प्रस्थिता। प्रधानमन्त्री नरेन्द्रमोदी अद्य गृहमन्त्रिणे अमितशाहाय जन्मदिवसस्य शुभकामनाः प्रदत्तवान्। श्रीमोदिना प्रोक्तं यत् श्रीशाह जनसेवार्थं समर्पणार्थम् अपि च परिश्रमार्थं सर्वत्र प्रशंसितोऽस्ति। श्रीमोदी एतदपि अवादीत् यत्
भारतस्य आन्तरिक सुरक्षा व्यवस्थां सुदृढीकर्तुं श्रीशाहः बहवः प्रयासान् अकरोत्। प्रधानमन्त्री श्रीशाहस्य दीर्घायु स्वस्थ जीवनार्थं च कामनाम् अकरोत्। बिहार विधानसभा निर्वाचने शासितदलं विपक्षिदलानि च मतदातॄन् आकर्ष्टुम् अनेकानि वचनानि यच्छन्ति। राष्ट्रिय जनतादलस्य नेता तेजस्वी यादवः उक्तवान् यत् यदा महासंयुतिः सत्तायाम् आगमिष्यति तदा सर्वाभ्यः स्वयं सहायता समूह सम्बद्धाभ्यः महिलाभ्यः प्रतिमासं 30,000 रूप्यकाणां वेतनं, स्वास्थ्यागोपः, अन्यलाभाश्च प्रदास्यन्ते। सभी जीविका दीदियों की बात को सुनकर के हम लोगों ने निर्णय लिया है कि जितनी जीविका सीएम दीदियां हैं यानी कम्युनिटी मोबिलाइजर्स हैं, उन सभी सीएम दीदियों को स्थायी कर उन्हें सरकारी कर्मचारी का दर्जा देकर उनके वेतन को 30,000 प्रति माह हम लोग करेंगे। भाजपादलस्य नेता नित्यानंद रायः तेजस्वी यादवस्य जीविकादीदी विषयकां घोषणां वञ्चना इति अवोचत्। तेनोक्तं यत् इयं घोषणा जनेषु भ्रामकतां जनयति। अपरत्र भाजपादलेन उक्तं यत् यदि एनडीए संयुतिप्रशासनम् आगमिष्यति चेत् राज्यं तीव्रगत्या विकासं प्राप्स्यति। भाजपादलस्य बिहार प्रदेशाध्यक्षः दिलीप जयसवालः विश्वासं प्रकटितवान् यत् बिहारस्य जनाः पुनरेकदा एनडीए संयुतौ बहुमतं प्रदास्यन्ति। जिस तरह से इन लोगों ने आपसी मतभेद और टिकट बंटवारे में जो चाल चरित्र चेहरा अपना दिखाया, मतदाता इस बात को समझ रही है कि जो महागठबंधन सीट का सही तरीके से बंटवारा नहीं कर सकता है, वो महागठबंधन बिहार का सरकार नहीं चला सकता। नौसेनायाः अधिकारिणम् अर्धवार्षिकं सम्मेलनं नवदिल्ल्याम् आरब्धम्। ऑपरेशन सिन्दूर इति अभियानस्य अनन्तरं नौसेनायाः नूतनाभियानानां सन्नद्धतां च निध्याय इदं सम्मेलनं महत्वपूर्णं वर्तते। इदं सम्मेलनं राष्ट्रियनेतृत्वस्य प्रशासनिकाधिकारिणां च मध्ये सम्पर्कसंवादयोः प्रभावी मञ्चः वर्तते। अथ च वर्तमान भूरणनीतिक परिदृश्ये बहुविध समाह्वानानां निराकरणे नौसेनायाः क्षमतायाः समीक्षां करोति। रक्षामन्त्री राजनाथ सिंहः श्वः नौसेनाधिकारिणः सम्बोधयिष्यति। 47-उत्तर-2000 विकसितभारतस्य रूपरेखां प्रस्तौष्यति। प्रमुखाधिकारिभिः सह नौसेना प्रमुखः भारतीय समुद्रक्षेत्रे सुरक्षास्थितेः सम्बद्धयोजनानां समीक्षाम् अपि करिष्यति। सूचना प्रसारण मन्त्रालयेन विशेषाभियानस्य अन्तर्गतं 93,400 अभियानानां माध्यमेन 73,900 संस्थानानां 4,100 वाहनानां च स्वच्छता कृता। मन्त्रालयेन उक्तं यत् अभियानस्य अन्तर्गतं आहत्य 1,50,000 किलोग्राम परिमितम् अवकरं विनष्टम्, येन मन्त्रालयेन 34,00,000 रूप्यकाणां राजस्वम् अपि प्राप्तम्। अभियानस्य अन्तर्गतं 1,300 जनानां समस्या प्रतिवेदनानि अपि दूरीकृतानि। प्रधान वैज्ञानिक परामर्शदेन प्रोफेसर अजय कुमार सूदेन देशे उत्तरदायी एआई इति कृत्रिम बुद्धिमत्ता स्वीकर्तुं कृषि लघु मध्यमोद्योगेभ्यः एआई प्लेबुक अथ एआई सैंडबॉक्स श्वेतपत्रम् इति प्रसारितम्। एते भारतस्य महत्वपूर्णक्षेत्रेषु कृत्रिम बुद्धिमत्ता समाधानं प्रवर्तितुं व्यावहारिकतां यच्छन्ति। एतद् व्यापक क्षेत्रीय परामर्शे विशेष परियोजनासु अन्येषु च विषयेषु प्राप्त परामर्शाधारितं वर्तते। युगाण्डादेशे कम्पाला गुलू राजमार्गे अद्य एकस्यां बहुवाहन दुर्घटनायां 63 जनाः मृताः। युगाण्डाया आरक्षिबलानामनुसारेण बसयानद्वयस्य परस्पर संघट्टे एका शृङ्खलाबद्धा प्रक्रिया उत्पन्ना, यया अनेकानि वाहनानि ध्वंसितानि। क्षेत्रीय ऋतुविज्ञान विभागेन दक्षिण पश्चिम बंगालखात्याम् उत्पन्नं निम्नापीडक्षेत्रं गहनापीड परिवर्तितुं शक्यते। तमिलनाडु, पुदुचेरी, उत्तरान्ध्रप्रदेशेषु वृष्टेः अनुमानं वर्तते। तीव्रवर्षाकारणेन तमिलनाडोः चेन्नई, चेंगलपत्तु, काञ्चीपुरम जनपदेषु विद्यालयेषु अवकाशः घोषितः। अस्माभिः वरिष्ठ वैज्ञानिकेन आर्के जीरामणिना सह अस्मिन् विषये वार्ता कृता। कुन्तक क्षेपकाय क्रीडकाय नीरज चोपड़ा इत्यस्मै भारतीय सेनायां लेफ्टिनेंट कर्नल इति मानदोपाधिः प्रदत्तः।
अद्य नवदिल्ल्यां रक्षामन्त्रिणा राजनाथसिंहेन तस्मै अयम् उपाधिः प्रदत्ता इति वार्ताः।